नमो आंजनेयम् नमो दिव्यकायम् नमो वायुपुत्रम् नमो सूर्यमित्रम् नमो निखिल रक्षाकरम् रुद्र रूपम् नमो मारुतिम् कामदूतम् नमामि नमो वानरेशम् नमो दिव्यभासम् नमो वज्रदेहम् नमो ब्रह्मतेजम् गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः श्रीवेङ्कटाचलाधीशम् श्रियाध्यासितवक्षसम् श्रितचेतनमन्दारम् श्रीनिवासमहं भजे अथ सङ्कल्पः श्रीमदादिवराहक्षेत्रे विराजमानस्य अखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीपद्मावती जानेः भगवतः श्रीवेङ्कटेश्वरस्वामिनः सन्निधौ धर्मविग्रहस्य श्रीरामचन्द्रप्रभोः पादसेवकस्य हनुमतः प्रसादेन अस्मिन् भुवने विशूचिकाकृमिजनिता समस्तदुष्प्रभावा निर्मूलनद्वारा सर्वेषाम् आस्तिकमहाजनानाम् सर्वविधसुस्थिरतासिद्ध्यर्थम् विद्यावित्तव्यापार देशरक्षणादिरङ्गेषु सर्वतोमुखाभिवृद्धिद्वारा श्रीरामराज्यस्य पुनर्व्यवस्थापनार्थम् सद्भावानाम् सत्सङ्कल्पानाम् सत्कार्याणाञ्च सर्वतोमुख विजयसिद्ध्यर्थम् भारतवर्षस्य अभिवृद्धौ निमग्नानाम् अधिकारिणाम् सैनिकानाम् कर्षकवणिगादीनाम् उपाध्याय वैज्ञानिक वैद्यादीनाम् च सर्वेषाम् सकुटुम्बानाम् आयुरारोग्यैश्वर्य सद्बुद्धीत्यादि सर्वशुभफलप्राप्त्यर्थम् श्रीरामचन्द्ररूपान्तरस्य श्रीमद्वेङ्कटेश्वरपरब्रह्मणः श्रीमदाञ्जनेयस्य च परिपूर्णानुग्रहसिद्ध्यर्थम् श्रीमद्वाल्मीकिरामायणान्तर्गते सुन्दरकाण्डे यथाशक्ति चतुर्विंशसर्गश्लोकपारायणम् श्रीधन्वन्तरिमन्त्रपारायणम् तथा श्रीवेङ्कटेश्वरसहस्रनामस्तोत्रपारायणम् च अन्योन्यसाहाय्येन आचार्यमुखेन करिष्यामहे श्रीरामप्रार्थना रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः श्री आञ्जनेय प्रार्थना गोष्पदीकृतवाराशिम् मशकीकृतराक्षसम् रामायण महाबाला रत्नं वन्दे निरात्मजम् श्रीवाल्मीकिप्रार्थना कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् श्रीहनुमते नमः अथ सुन्दरकाण्डे चतुर्विंशः सर्गः दीनो वा राज्यहीनो वा यो मे भर्ता समे गुरुः
समे गुरुः तं नित्यं तं नित्यं अनुरक्तास्मि अनुरक्तास्मि यथा सूर्यं यथा सूर्यं सुवर्चला सुवर्चला दीनोवा दीनोवा राज्यहीनोवा राज्यहीनोवा यो मे भर्ता यो मे भर्ता समे गुरुः समे गुरुः तं नित्यं तं नित्यं अनुरक्तास्मि अनुरक्तास्मि यथा सूर्यं सुवर्चला सुवर्चला यथा शचि महाभागा महाभागा चक्रं समुपतिष्ठति चक्रं समुपतिष्ठति अरुन्धति अरुन्धति वसिष्ठञ्च वसिष्ठञ्च रोहिणी रोहिणी शिशिनं यथा यथा शचि महाभागा महाभागा चक्रं चक्रं समुपतिष्ठति समुपतिष्ठति अरुन्धति अरुन्धति वसिष्ठञ्च वसिष्ठञ्च रोहिणी रोहिणी शिशिनं यथा शिशिनं यथा लोपा मुद्रा यथागस्त्यं सुकन्या यवनं यथा सावित्री सत्यवन्तं च कपिलं श्रीमती यथा लोपा मुद्रा यथागस्त्यं सुकन्या यवनं यथा सावित्री सत्यवन्तं च कपिलं श्रीमती यथा सौदासं मदयन्तीव केशिनी सगरं यथा नैषधं दमयन्तीव भैमी पतिमनुव्रता तथाहं इक्ष्वाकुवरं रामं पतिमनुव्रता सौदासं मदयन्तीव केशिनी सगरं यथा नैषधं दमयन्तीव भैमी पतिमनुव्रता तथाहं इक्ष्वाकुवरं रामं पतिमनुव्रता सीतायाः वचनं श्रुत्वा राक्षस्यः क्रोधमूर्च्छिताः भर्त्सयन्ति स्म परुषैः वाक्यैः रावणचोदिताः सीतायाः वचनं श्रुत्वा राक्षस्यः क्रोधमूर्च्छिताः भर्त्सयन्ति स्म परुषैः वाक्यैः रावणचोदिताः दीनो वा राज्यहीनो वा यो मे भर्ता समे गुरुः तं नित्यं अनुरक्तास्मि यथा सूर्यं सुवर्चला यथा शचि महाभागा चक्रं समुपतिष्ठति अरुन्धति वसिष्ठञ्च रोहिणी शिशिनं यथा लोपा मुद्रा यथागस्त्यं सुकन्या यवनं यथा सावित्री सत्यवन्तं च
सत्यवंतं च कपिलं कपिलं श्रीमती यथा श्रीमती यथा सौदासं सौदासं मदयन्तीव मदयन्तीव केशिनी केशिनी सगरं यथा सगरं यथा नैषधं नैषधं दमयन्तीव दमयन्तीव भैमी भैमी पतिमनोव्रता पतिमनोव्रता तथाहं तथाहं इक्ष्वाकुवरं इक्ष्वाकुवरं रामं रामं पतिमनोव्रता पतिमनोव्रता सीतायाः सीतायाः वचनं श्रुत्वा वचनं श्रुत्वा राक्षस्यः राक्षस्यः क्रोधमूर्च्छिताः क्रोधमूर्च्छिताः भर्त्सयन्ति स्म भर्त्सयन्ति स्म परुषैः परुषैः वाक्यैः वाक्यैः रावणचोदिताः रावणचोदिताः इति सुंदरकांडे सुंदरकांडे चतुर्विंशे सर्गे चतुर्विंशे सर्गे पञ्चश्लोकाः पञ्चश्लोकाः श्रीरामस्तुतिः आपदामपहर्तारं दातारं सर्वसंपदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं फलश्रुतिः बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोहिता अजाड्यं वाक्पटुत्वञ्च हनुमत्स्मरणात् भवेत् श्रीहनुमते नमः अथ धन्वन्तरिध्यानम् अच्युतानन्द गोविन्द विष्णो नारायणामृता रोगान्मे नाशयाशेषान् आशु धन्वन्तरे हरे आरोग्यं दीर्घमायुष्यं बलं तेजोधिरं श्रियं स्वभक्तेभ्यो गृह्णन्तं वन्दे धन्वन्तरिं हरिं धन्वन्तरेरिमं श्लोकं भक्त्या नित्यं पठन्ति ये अनारोग्यं न तेषां स्यात् सुखं जीवन्ति ते चिरम् ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय वज्रजलौकहस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय महाविष्णवे स्वाहा ॐ वासुदेवाय विद्महे सुधाहस्ताय धीमहि तन्नो धन्वन्तरिः प्रचोदयात् अथ अथ श्रीवेङ्कटेश्वर श्रीवेङ्कटेश्वर सहस्रनामस्तोत्रम् सहस्रनामस्तोत्रम् बुद्धो विशुद्धः बुद्धो विशुद्धः सर्वज्ञः सर्वज्ञः क्रतुहिंसा क्रतुहिंसा विनिन्दकः विनिन्दकः त्रिपुरस्त्री त्रिपुरस्त्री मानभङ्गः मानभङ्गः सर्वशास्त्र सर्व शास्त्र विशारदः विशारदः निर्विकारः निर्विकारः निर्ममश्च निर्ममश्च निराभासः निराभासः निरामयः निरामयः जगन्मोहक जगन्मोहक धर्मी च धर्मी च दिग्वस्त्रः दिग्वस्त्रः दिक्पतीश्वरः दिक्पतीश्वरः कल्की कल्की म्लेच्छप्रहर्ता च म्लेच्छप्रहर्ता च दुष्टनिग्रह दुष्टनिग्रह कारकः कारकः धर्म धर्म प्रतिष्ठाकारी च प्रतिष्ठाकारी च चातुर्वर्ण्य चातुर्वर्ण्य विभागकृतु विभागकृतु युगान्तकः युगान्तकः युगाक्रान्तः युगाक्रान्तः युगकृतु
युगकृतु युगभासकः युगभासकः कामारिहि कामारिहि कामकारी च कामकारी च निष्कामः निष्कामः कामितार्थतः कामितार्थतः कामितार्थदः कामितार्थदः भर्गो वरेण्यम् भर्गो वरेण्यम् सवितुः सवितुः शार्ङ्गी शार्ङ्गी वैकुण्ठमन्दिरः वैकुण्ठमन्दिरः हयग्रीवः हयग्रीवः कैटभारिः कैटभारिः ग्राहघ्नः ग्राहघ्नः गजरक्षकः गजरक्षकः इति श्रीवेङ्कटेश्वर श्रीवेङ्कटेश्वर सहस्रनामस्तोत्रे सहस्रनामस्तोत्रे पञ्चश्लोकाः पञ्चश्लोकाः अथ नवग्रह प्रार्थना आरोग्यं पद्मबन्धुर्वितरतु नितरां सम्पदं शीतरश्मिः भूलाभं भूमिपुत्रः सकलगुणयुतां वाग्विभूतिं च सौम्यः सौभाग्यं देवमन्त्री त्रिभुभयशमनं भार्गवः शौर्यमार्गिः दीर्घायुः सैंहिकेयः विपुलतरयशः केतुः आचन्द्रतारम् अरिष्टानि प्रणश्यन्तु दुरितानि भयानि च शान्तिरस्तु शुभं मेऽस्तु ग्रहाः कुर्वन्तु मङ्गलम् अथ क्षमा प्रार्थना यदक्षरपदभ्रष्टम् मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते अथ भगवत्समर्पणम् कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि अथ मङ्गलम् श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् శ్రీవేంకటనివాసాయ శ్రీనివాసాయ మంగళం మూడో తారీఖు నమో ఆంజనేయం నమో దివ్యకాయం నమో వాయుపుత్రం నమో సూర్యమిత్రం నమో నిఖిలరక్షాకరం రుద్రరూపం నమో మారుతిం కామదూతం నమామి నమో వానరేశం నమో దివ్యభాసం నమో వజ్రదేహం నమో బ్రహ్మతేజం